नमः सर्वेभ्यः। लघुसिद्धान्तकौमुद्याः अस्मिन् वर्गे सर्वेषां स्वागतम्। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। मतुवसो रुसंबुद्धौ छन्दसि अत्र अनुनासिकः पूर्वस्य तु वा आतोटि नित्यम् अनुनासिकात् परोऽनुस्वारः समस्सुटि पुमः खय्यं परे नश्छव्यप्रशान् उभयथर्क्षु दीर्घादटि समानपादे नृ-नृपे स्वतवान् पायौ कानां रेडिते ढोढे लोपः रोरि खरवसानयोर्विसर्जनीयः रोस्सुपि भो भगो अघो अपूर्वस्य योषि व्योर्लघुप्रयत्नतरः शाकटायनस्य लोपशाकल्यस्य ओतोगार्ग्यस्य उञ्च पदे हलि सर्वेषां मोनुस्वारः नश्चापदान्तस्य झलि मोराजिसमह्क्वौ हेमपरे वा न परे नः ङ्णोः कुक्टुक्षरि डस्सिधुट् नश्च षितुक् ङमो ह्रस्वादचिङमुन्नित्यं मय उञ्यो वो वा विसर्जनीयस्य सः शर्परे विसर्जनीयः वा शरि कुप्वोः कः पौच सोपदादौ इणशः नमस्पुरसोर्गत्योः इदुरुपधस्य च प्रत्ययस्य। लघुसिद्धान्तकौमुद्याः हल् सन्धि प्रकरणे द्वितीयः खण्डः अस्माभिः अधीयते, यत्र केषाञ्चित् आगमानां विषये वयं जानीमः। गतवर्गे अस्माभिः दृष्टम् आगमः त्रिविधः भवति, टित् कित् मित् चेति। यत्र टकारः इत्संज्ञकः सः टित् आगमः इत्युच्यते। ककारः इत्संज्ञकश्चेत् कित्, एवं मकारः इत्संज्ञकश्चेत् मित् भवति। किमर्थम् एवं इत्संज्ञकवर्णाः योज्यन्ते आगमे इति चेत्, आगमः कुत्र भवेत् इति निर्णयं कर्तुं तत्र परिभाषाद्वयं विद्यते। आद्यन्तौ टकितौ मिदचोन्त्यात् परः। आदि अन्तौ टकितौ टित् कित् आदि अन्त। यथासंख्यं कुर्मः चेत् टित् आदौ भवति, कित् अन्ते भवति इत्यर्थः लभ्यते। स्थानी षष्ठी विभक्त्या निर्दिश्यते सूत्रे। तस्य स्थानिनः आदौ वर्णाः योजनीयाः चेत् सः आगमः टित् क्रियते पाणिनिना। अन्ते योजनीयः चेत् कित् आगमः क्रियते। मित् इति तृतीयः यः आगमः सः अन्त्याद् अचः परः भवति। शब्दे यावन्तः अज् वर्णाः भवन्ति तेषां यः अन्तिमः अज् वर्णः तस्माद् अनन्तरं मित् आगमः भवति इति व्यवस्था। अतः हलन्तः शब्दः चेत् तत्र अन्ते विद्यमानात् व्यञ्जनात् पूर्वं अचः अनन्तरम् आगमः भवति। अजन्तः शब्दः चेत् अन्ते एव भवति इति तात्पर्यं भवति। अत एव टित् आदौ कित् अन्ते मित् अन्त्यादचः परः भवति इति आगमानां सामान्यं ज्ञानम्। इदानीं लघुकौमुदीक्रमेण आगमविधायकानि कानिचन सूत्राणि वयं पश्यामः। अद्यतनवर्गे कुक् टुक् इति आगमद्वयम् एकेनैव सूत्रेण विधीयते। ततश्च धुट् इति आगमः सूत्रद्वयेन विधीयते। एतेषां विषये ज्ञातुं प्रयत्नं कुर्मः। आदेशसन्धयः प्रायः सर्वैः ज्ञातपूर्वाः एव स्युः, यतोहि सामान्यतः अपि तेषाम् अध्ययनं क्रियते।
किन्तु एते आगमाः प्रायेण नूतनाः स्युः। ङमुडागमं विहाय अन्ये आगमसन्धयः प्रारम्भिकस्तरे न पाठ्यन्ते नापेक्ष्यन्ते अपि। प्रायेण एते सर्वे आगमाः विकल्पेन भवन्ति, अतः तान् विना अपि प्रयोगः निर्वोढुं शक्यः इत्यतः यदा सूत्राणाम् अध्ययनं क्रियते तदा एव एतेषां परिचयः भवति। उदाहरणानि अपि कदाचित् विरलानि एव भवन्ति, अतः पूर्वं ज्ञानं नास्ति चेदपि चिन्ता मास्तु। इदानीं सूत्रमुखेन वयम् एतेषां विषये ज्ञातुं प्रयत्नं कुर्मः। तत्र प्रथमं सूत्रमस्ति ङणोः कुक् टुक् शरि। अष्टाध्यायीं पश्यामः चेत् अस्मिन् अध्याये एव अस्माभिः दृश्यमानः अस्ति। तत्र अनुस्वारः सूत्रद्वयेन ततश्च मोनुस्वारः इत्यस्य अपवादभूताः दत्ताः अत्र। सो 8.3.23 इत्यारभ्य 27 पर्यन्तं। ततः परं ङणोः कुक्टुक्षरि डसि धुट् नश्च शीतुक् ङमो ह्रस्वानचि ङमुन्नित्यम् इत्येतैः पञ्चभिः सूत्रैः आगमाः विधीयन्ते। एते आगमाः इदानीम् अस्माभिः अधीयन्ते। अतः अत्र हेमपरे वा इति सूत्रात् वा इति अनुवृत्तिः अस्मिन् सूत्रे अस्ति। पूर्वत्रासिद्धम् इत्यधिकारः संहिताधिकारः, ततः पूर्वमेव आरब्धः पदस्य इति अधिकारः, एवं त्रयः अपि अधिकाराः अत्र विद्यन्ते। पदस्य इति षष्ठ्यन्तम् अधिक्रियते ङणोः ङकार णकारयोः, अतः पदान्तयोः ङकार णकारयोः येन विधिस्तदन्तस्य इत्यनेन पदान्तयोः ङकार णकारयोः कुक् टुक् इति आगमद्वयं प्रथमा विभक्तौ, शरी इति सप्तमी, शरी परे ङकार णकारयोः कुक् टुक् इति आगमौ भवतः वा विकल्पेन भवतः इति सूत्रार्थः। सो पदान्तयोः ङकार णकारयोः कुक् टुकौ आगमौ वास्तः शरि इति सूत्रार्थः। तत्र सूत्रार्थे पदान्तयोः इत्यंशः नास्ति, तदर्थमेव मया अत्र कंसयोः भिन्नवर्णे दत्तं। लघुसिद्धान्तकौमुद्याः सूत्रार्थः ङकार णकारयोः कुक्टुकौ आगमौ वास्तः शरि इत्येव अस्ति। पदाधिकारः ज्ञातः इति मत्वा तेन त्यक्तं स्यात्। शर् शर् ज्ञायत एव। तत्र ङकार णकारयोः कुक् टुक् इत्युच्यते। तत्र स्थानिद्वयम् अस्ति, आगमद्वयम् अस्ति, अतः यथासङ्ख्यमनुदेशसमानाम् इत्यनेन ङकारस्य कुक् आगमः णकारस्य टुक् आगमः इति ज्ञायते। आगमानां स्वरूपविषये गतवर्गे एव वयं ज्ञातवन्तः। कुक् इत्युक्ते वस्तुतः तत्र किं किम् अस्ति? ककारः अस्ति, आदौ ककारः, ततः परम् उकारः, ततः परं पुनः ककारः अस्ति। अत्र वस्तुतः आगमः ककारागमः एव। सो प्रथमः वर्णः आगमवर्णः, उकारः उच्चारणार्थः, केवलम् उच्चारणार्थमस्ति, न श्रूयते। ककारः इत् संज्ञकः अस्ति, अतः सोऽपि न श्रूयते। कित्वात् आद्यन्तौ टकितौ इत्यनेन ङकारस्य अन्ते ककारः। सो ङकारः अस्ति अत्र, ङ कुत्र ककारः योजनीयः इति प्रश्नः। आदौ योजनीयं वा अन्ते योजनीयं वा इति प्रश्नः। कुक् इति कित् आगमः अस्ति, अतः अन्ते एव योजनीयः। ङ क इति भवति। आगमं कुर्मः चेत् ङकाराद् अनन्तरं ककारः भवति।
एवमेव णकारस्य टुक् आगमः इत्युक्ते अत्रापि णकारः अस्ति, आगमवर्णः तकारः, अयमपि कित् आगमः। अत्र भ्रमः मास्तु, अयं टित् नास्ति, टकारः श्रूयते, टकारः एव आगमः, इद्वर्णः नास्ति। अत्रापि कित् एव आगमः, अतः णकाराद् अनन्तरं टकारस्य योजनं क्रियते, ण ट इति भवति यदा आगमं कुर्मः। सो उभौ अपि आगमौ कित् आगमौ ङकार णकारयोः अन्त्यावयवौ भवतः, अर्थात् ङकाराद् अनन्तरं ककारः आगमः भवति, णकाराद् अनन्तरं टकारः आगमः भवति। कदा भवति? शरिपरे इति सूत्रार्थः। अत्र पदान्ते ङकारः, ततः अग्रे शर्वर्णः अस्ति चेत् ङकारस्य अन्तावयवत्वेन कुक् इति आगमः भवति। ङणोः इति षष्ठी स्थानी, कुक् टुक् इति प्रथमा, शरि इति सप्तमी। उदाहरणं पश्यामः। प्राङ् इति शब्दः अस्ति, प्राञ्च् इति चकारान्तः शब्दः, प्राङ् प्राञ्चौ प्राञ्चः इति भवति। पूर्वस्यां दिशि गच्छति अथवा विद्यते इत्यर्थः। तत्र प्राङ् षष्ठः इत्यस्ति, तत्र पदान्ते ङकारः अस्ति प्राङ् इत्यत्र, अग्रे षकारः शर्वर्णः। अधुना ङकारात् अनन्तरं ककारः कुक् आगमः क्रियते, तदा प्राङ्क् षष्ठः। शकारे परे ङकारस्य वा कुक् आगमः, तेन प्राङ्क् षष्ठः। प्राङ् षष्ठः इति स्थिते मध्ये ककारस्य आगमः भवति, प्राङ्क् षष्ठः इति रूपं भवति। अत्र अग्रे एकं वार्तिकं विद्यते, चयोद्वितीया शरि पौष्करसादेरिति वाच्यम् इति वार्तिकम्। सरलमेव, किमुच्यते? चयः द्वितीयाः शरी, चै वर्णस्य स्थाने। चै इत्युक्ते किं? चटतकप, चटतौ कपै, वर्गप्रथमाः इत्यर्थः। चयः शरिपरे, वर्गद्वितीयाः विकल्पेन भवन्ति इति वार्तिकस्य अर्थः। चै इत्यनेन चटत कप इति वर्गप्रथमाः उच्यन्ते, शर् शरिपरे, द्वितीयाः इत्युक्ते ख छ ठ थ फ, अत्र मुद्रणदोषः अस्ति, अत्र फकारः, ख छ ठ थ फ। वर्गद्वितीयाः महाप्राणवर्णाः आदेशाः भवन्ति पौष्करसादेः। पौष्करसादिः इति वार्तिककारात् पूर्वकालिकः वैयाकरणः, यथा शाकल्यः शाकटायनः इत्यादि अस्ति, एवं पौष्करसादिः इति कश्चित् आचार्यः, तस्य मते शरिपरे चैवर्णानां स्थाने द्वितीयाः महाप्राणवर्णाः आदेशाः भवन्ति। अतः विकल्पः तस्य आचार्यस्य मते भवति, अन्येषां मते न भवति इत्यतः विकल्पः उच्यते। इदानीम् अस्माभिः यदा आगमः कृतः, कुक् इति आगमः, सः चैवर्णः भवति, वर्गप्रथमः। अग्रे शर्वर्णः विद्यते, अतः वर्गद्वितीयः अत्र आदेशः भवति, प्राङ्क् षष्ठः। अत्र चै अस्ति, चैवर्णः, अग्रे शर्वर्णः अस्ति, चयः स्थाने वर्गद्वितीयः नाम खकारः, ककारस्य स्थाने खकारः विकल्पेन आदेशः भवति, तदा प्राङ्क् षष्ठः इति भवति।
एवं च अत्र रूपत्रयं सिद्ध्यति। यदा खकारादेशः क्रियते तदा प्राङ्ख् षष्ठः। यदि इदं वार्तिकं नोपयुज्यते, केवलं कुगागमः क्रियते, तदा प्राङ्क् षष्ठः। यदा तु कुक् आगमः एव न क्रियते, सोऽपि विकल्पः, तदा प्राङ् षष्ठः इति रूपत्रयमपि संहितायां सत्याम् एव साधु। Please remember, we are only talking about the presence of samhita. Samhitayam satyamapi evam rupatrayam bhavati iti tatparyam. Samhita nasti chet kopi sandhihi na bhavati. Punaha तदेव। एवं च अत्र रूपत्रयं भवति। इदानीं टुक् आगमस्य उदाहरणं पश्यामः। सुगण् षष्ठः इत्यस्ति। सुगण् इति णकारान्तः शब्दः। यः सम्यक् गणयति सः सुगण् इत्युच्यते। सुगण् षष्ठः इत्यत्र ङणोः कुक्टुक् शरी इत्यनेन णकारादनन्तरं तकारागमः क्रियते। सुगण्ट् षष्ठः। ततः चयोद्वितीयाश्चरि पौष्करसादेरिति वाच्यम् इति वार्तिकेन टकारस्य स्थाने ठकारादेशः क्रियते, तदा सुगण्ठ षष्ठः। सूत्रवार्तिकयोः उभयोः प्रवृत्तौ। सूत्रम् इत्युक्ते ङणोः कुक्टुक्षरी इति सूत्रेण टुगागमः, ततश्च चयोद्वितीयाः इति वार्तिकेन द्वितीयादेशः। उभयं भवति चेत् सुगण्ठ षष्ठः इति रूपं भवति। यदा तु आगमः एव प्रवर्तते, वार्तिकं न प्रवर्तते, केवलं ङणोः कुक्टुक्षरी इति टुगागमः क्रियते, तदा सुगण्ठ षष्ठः इति रूपं भवति। सोऽपि विकल्पः, टुगागमः अपि विकल्पेन इव विधीयते, अतः उभयोः अप्रवृत्तौ। सूत्रम् अपि न प्रवर्तते, वार्तिकमपि न प्रवर्तते चेत् सुगण् षष्ठः इत्यपि रूपं भवति। रूपत्रयमपि साधु भवति। उभयथा ङकारस्य कुगागमे एवं णकारस्य टुगागमे रूपत्रयं भवति इति तात्पर्यम्। कः अर्थः? सुगण् इत्युक्ते यः सम्यक् गणयति। षष्ठः, इदानीं बहवः पुत्राः सन्ति, तेषु षष्ठः पुत्रः सम्यक् गणयति इति चेत् सुगण् षष्ठः इति वक्तुं शक्यते। एवं ङणोः कुक्टुक्षरी इति आगमविधायकं प्रथमं सूत्रं, तेन ङकारणकारयोः कुक् टुक् इति आगमद्वयं विधीयते। अग्रे गच्छामः। अग्रिमं सूत्रमस्ति डः सि धुट् इति। अग्रिममेव सूत्रम्। अत्रापि वा इति अनुवर्तते, पूर्ववत् अधिकारः सर्वोऽपि अस्ति। अत्र पदस्य इति षष्ठी विभक्तौ अधिकारः, किन्तु डः इत्यस्य विशेषणम्। अत्र डः इति पञ्चमी विभक्तिः, अतः पदात् इति पञ्चम्यन्ततया तस्य विपरिणामः स्वीक्रियते। डात् परस्य, पदान्तात् डकारात् परस्य सस्य धुड् वा भवति इति सूत्रार्थः दत्तः। अत्र सूत्रार्थविषये कथं सूत्रार्थः भवति इति किञ्चित् विचारणीयमस्ति। धुट् इति प्रथमा विभक्तिः, धकारः तित् आगमः भवति इति ज्ञायते, किन्तु कस्य आगमः भवति इति प्रश्नः भवति। पूर्वतनसूत्रे षष्ठी विभक्तिः आसीत्, षष्ठी विभक्तिः एव स्थानी इति ज्ञायते, किन्तु कदाचित् किं भवति, केषुचित् सूत्रेषु, केवलम् अस्मिन् सूत्रे इति नास्ति, एवं भवति, कदाचित् व्याकरणशास्त्रस्य सूत्रेषु
पंचमी विभक्तिः भवति, सप्तमी विभक्तिः भवति, षष्ठी विभक्तिः न भवति। तदा किं करणीयम् इति प्रश्नः भवति। एवमेव अस्माभिः एकः पूर्वपरयोः इति अधिकारे आसीत्। तत्र सर्वत्र आत् अचि गुणः, आदेचि वृद्धिः इति पंचमी सप्तमी आसीत्, किन्तु तत्र अधिकारः अपि आसीत्। किमिति अधिकारः? पूर्वपरयोः एकः आदेशः इति षष्ठी विभक्तिः अधिकारेण लभ्यते इति। किन्तु अन्येषु केषुचित् सूत्रेषु किं भवति? पंचमी सप्तमी भवति, षष्ठी विभक्तिः न निर्दिश्यते। तत्र किं करणीयम् इति प्रश्ने काचित् परिभाषा विद्यते। उभयनिर्देशे पंचमी निर्देशः बलीयान् इति परिभाषा सूत्रं न। काश्चन परिभाषाः सूत्रेषु एव पठिताः, परिभाषा सूत्रम् इत्येव भवति। तद् अतिरिच्य अपि केचन नियमाः पृथक् परिभाषारूपेण उच्यन्ते। परिभाषा ग्रन्थाः अपि व्याकरणशास्त्रे सन्ति, परिभाषेन्दुशेखरः इत्यादयः। तत्र इयं परिभाषा पठ्यते उभयनिर्देशे। उभयनिर्देशः इत्युक्ते सप्तमी विभक्तिः पंचमी विभक्तिः इति उभयोः निर्देशः यत्र भवति तत्र पंचमी निर्देशः बलीयान्। कः अर्थः इति पश्यामः। इदानीं धुट् इति आगमः अस्ति। आगमः प्रथमा विभक्त्या उच्यते। डः इति पंचमी विभक्तिः अस्ति। एवं सि इति सप्तमी विभक्तिः अस्ति। कस्य धुडागमः भवति? डकारस्य भवति वा सकारस्य भवति वा? मध्ये अन्यत् किमपि नास्ति, अन्यः कोऽपि वर्णः नास्ति। कदाचित् पूर्वम् एकः वर्णः, मध्ये एकः, ततः एकः इति चेत् मध्ये विद्यमानः वर्णः स्थानी इति वक्तुं शक्यते। अत्र तु तथा नास्ति। डकारः अस्ति, सकारः अस्ति। डः इति पंचमी विभक्तिः यत्र भवति तत्र किं वदामः? तस्मादित्युत्तरस्य इति परिभाषा भवति। डकारात् परस्य वर्णस्य धुडागमः इत्यर्थः अनया परिभाषया लभ्यते। सि इति सप्तमी विभक्तिः यत्र अस्ति तत्र तस्मिन् इति निर्दिष्टे पूर्वस्य इति परिभाषया सकारात् पूर्वस्य वर्णस्य धुडागमः इत्यर्थः भवति। डकारात् परस्य धुडागमः, सकारात् पूर्वस्य, किन्तु मध्ये किमपि नास्ति। डकारः अस्ति, सकारः अस्ति, अतः उभयं भवितुं न शक्नोति। So please understand, there are some cases where if you have A plus B plus C, like we have seen this in, say, anachicha. Achah parasya yaraha dvevastah natu achi. Okay. So if you have A, B, C, A is in Panchami, B is in Shashti, C is in Saptami, this is fine. So A comes before, C comes after, and for B we have a Karya. But in this particular case, we only have A plus B. There are only two particles. Panini is using Panchami and he is using Saptami. When he says Panchami, it means we have to act on a particle which is after A. But when we use a Saptami on B, it means we have to act on a particle before B. So what do we do in this particular case is a problem. It is a clash between sutras. Okay. So should we do the Karya on the particle after A, which is actually B, or should we do the Karya on the particle before B, which is actually A? So in this particular case, the Paribhasha says, Panchami Nirdeshaha Baliyan. Panchami Vibhakyantataya Yaha Nirdeshaha Kriyate Tasya Balavatvam Bhavati. Kimartham Ityapi Yuktihi Asti. Tatra Paribhashayaha Sankhyaam Pashyamaha Chet Tasminniti Nirdishte Purvasya
तस्मादित्युत्तरस्य परसूत्रम् अस्ति। व्याकरणशास्त्रे परसूत्रस्य बलवत्वं भवति। अस्माभिः एतावता न दृष्टं विप्रतिषेधे परङ्कार्यम् इति नियमः अस्ति। Wherever there is a clash between sutras, the later sutra will always take the precedence. Because of that, अत्र पंचमी विभक्तौ यदुच्यते अर्थात डकारात् परस्य धुट् इत्येव अर्थः स्वीक्रियते। एतादृश संदर्भे डात् इति पंचमी बलीयान् इति उक्तत्वात् पंचमी निर्देशः तथैव भवति। सि इति सप्तमीं षष्ठ्यन्तेन परिवर्तयति, षष्ठी प्रकल्पिका iti uchyate. So basically when there is panchami and saptami, panchami retains its meaning whereas saptami is treated like shashti ityartha. Atayeva sutrarthe dat parasya sasya dhudagamaha ityartha dattaha. Yadyapi sutre si iti saptami shruyate तत्र डात् परस्य सस्य धुडागमः सकारः एव स्थानी तस्य धुडागमः भवति। तर्हि कुत्र भवति? सकारस्य आद्यवयवः धकारः भवति इत्यर्थः लभ्यते। तदेव सूत्रार्थेन उक्तं डात् परस्य सस्य धुट् वा भवति इति। सो पदान्ते डकारः अस्ति, तस्मात् परस्य सकारस्य धुडागमः सकारस्य आदौ भवति. There is a difference. If you do the dhudagama for the dakara, we would have to put it before the dakara because it is a tit agama. We would have to put it before the dakara, which is not correct. So the sthani is the sakara and we add the dhudagama to the beginning of sakara. Okay. षड् सन्तः इत्यस्ति। अत्र षड् पदान्ते डकारः, अग्रे सकारः अस्ति, सकारस्य आदौ धुट् इति आगमः भवति, तदा षड् ध सन्तः इति भवति। सकारस्य आदौ धुडागमः क्रियते। षष् सन्तः सम्पूर्णां प्रक्रियां पश्यामः चेत् वयं जानीमः षष् इति स्थिते आदौ झलाञ्जषोन्ते इत्यनेन जष्ट्वं भवति षड् सन्तः। ततः डसि धुट् इत्यनेन सकारस्य धुडागमः षड् ध सन्तः। ततः खरि च धकारस्य सकारे परे when followed by sakara धकारस्य स्थाने तकारादेशः भवति षड् त् सन्तः। खरिपरे झलां चर्त्वं भवति। इदानीं पुनः षड् त् इत्यत्र खरिपरे झलां चर् भवति इत्यनेन डकारस्य स्थाने टकारः भवति षट्सन्तः इति रूपं भवति। षट्सन्तः टकारः तकारः उभयं श्रूयते। यदा तु धुडागमः न क्रियते, धुडागमः वैकल्पिकः अस्ति, धुडागमः न क्रियते चेत् षट् सन्तः इत्येव रूपं भवति। So there are two forms here, षट् सन्तः and षट् सन्तः। अत्र ष्टुनाष्टुः इति ष्टुत्वं न भवति वा इति केनचित् पृष्टमस्ति। किमुत्तरम्? सम्यक्. So the question was, you have dakara and you have takara. Can we do a shtutva here? So I am glad many people are giving the answer. So there is napadanta toranam. Okay, padante dakarah tavargah asti, tatah parasya tavargasya shtutvam na bhavati. Atayeva
षट् सन्तः षट् सन्तः इति रूपद्वयम्. Actually, that is precisely the reason why Panini added this takara to the beginning of sakara. He did not do it like the previous case. In the previous sutra, what did he do? He added the kakara to the end of ngakara or nakara, right? So it was cook and took. Similarly, if it was a dhuk agama here, he could have added it to dakara, to the end of dakara. For us, it appears as if it's the same. It's anyway coming in between, but it is not the same. If we had added this dhakara, I don't know how many of you can appreciate it. So we have shad and we have santaha. So Paninina kim kritamasti atra dhakaraha agre sah takaraha bhavati atra yojitaha. यदि धकारः तकारो वा अत्र योज्यते तदा किं भवति ष्टुत्वं भवति, because then the takara would have been a part of this pada and it would not have been padante tavargat parasya takarasya. So if there is a takara which is a part of this pada, you have to do the shtutva. That is why Panini has added this takara to the sakara. So napadantattoranamiत्वेन ष्टुत्वं न भवेत् इत्येतदर्थमेव सकारस्य आगमः क्रियते, न तु डकारस्य आगमः क्रियते. Can I explain the Baliyan concept again? Okay, I'll just very quickly point it out. So basically what it says is, so wherever there is Saptami and Panchami, एकस्मिन् सूत्रे पंचमी विभक्तिः सप्तमी विभक्तिः उभयम् अस्ति चेत् षष्ठी विभक्तिः नास्ति चेत्, if you already have a षष्ठी तत्र समस्या न भवति. यत्र तु केवलं पंचमी सप्तमी श्रूयते षष्ठी न श्रूयते तदा किं करणीयं? षष्ठी नास्ति चेत् कार्यं कर्तुं न शक्यते. षष्ठी स्थाने योग. प्रत्यय विधानमेव केवलं पंचमी विभक्तिम् आश्रित्य तस्मात् परः प्रत्ययः इति क्रियते. अन्यत् किमपि कार्यम्, आदेशः, आगमः, लोपः इत्यादि यत् किमपि कार्यं करणीयं चेत् स्थानम् अपेक्षितं. कुत्र कार्यं क्रियते? स्थानं विना कार्यं कर्तुं न शक्यते. अतः षष्ठी विभक्तिः नास्ति चेत् कस्य कार्यं भवति इति वक्तुं न शक्नुमः. एवं च यत्र केवलं पंचमी सप्तमी तत्र पंचमी निर्देशः बलीयान् इत्युक्तत्वात् पंचम्याः यः अर्थः तस्मात् परस्य कार्यम् इति सः अर्थः स्वीक्रियते. सप्तमी विभक्तेः कः अर्थः? तस्मिन् परे पूर्वस्य कार्यम् इति वक्तव्यं, किन्तु तम् अर्थं परित्यज्य तस्यैव कार्यं भवति. So basically the Saptami behaves like Shashti is the Tatparya. So wherever there is Panchami and Saptami without a Shashti, the Saptami is behaving like Shashti. I was just wondering, Dut Agama for the next Pada, Parapada, is actually integral to the Pada. But this Shat Sabda and Dut Agama, they won't combine first because Dut is not part of that previous Pada. Purva Padasya Avayava Nasti. अतः किं न भवति? Therefore, you have to get ready both the pada before you do the sandhi. External sandhi. Internal sandhi. Shuddha, Dut plus C will be an internal sandhi here. Because Dut is agama for Santaha. That has to get ready. So, no, we are talking about Antaranga and Bahiranga between which two sutras? Hari Om. I cannot hear you. Can you hear me, Rama Bhagini?
Is it that I lost the audio? No, we can hear you, Bhagini. I can hear you. Okay. Okay. So I think he got offline. Okay. Sorry, I didn't understand his point. He was saying we will see that later. So there is one question here about anachicha. See, I'd like to mention one thing. Anachicha you can do almost anywhere, right? So whether you have a sandhi or not, yatra kutrapi achah paraha yarvarnah asti agre anach. So basically wherever you have a sanyuktakshara, you can do anachicha. So anachicha was pointed out only in yan sandhi because he had to introduce that concept of dvitva. So in almost any sandhi you can go and you can do anachicha and give rise to alternate forms, which is correct, but we don't always go into dvitva. Firstly, because dvitva is optional. Secondly, in any particular case, if we keep on doing optional dvitva for the different possible letters, we get a lot of optional forms, right? So sarvatra anachicha iti dvitvasya vishaye ज्ञातव्यं यत्र द्वित्वं प्रयुक्तमस्ति तत्र अनेन द्वित्वं भवति इति जानीमः, किन्तु सर्वेषु सन्धिषु अस्माभिः द्वित्वं न प्रदर्श्यते, प्रदर्शयितुं न शक्यम्. But theoretically correct. Say if you do dvitva here, then you may get many more forms, not just these three. Tatra prang shashtaha ityatra va द्वित्वं क्रियते चेत् निश्चयेन बहूनि रूपाणि लभ्यन्ते. वस्तुतः सुध्युपास्यः इत्यत्रैव सिद्धान्तकौमुदीं पश्यामः चेत् तत्र 4 रूपाणि प्रदर्श्यन्ते, न तु केवलं रूपद्वयम्. एवमेव अन्येषां वर्णानां द्वित्वं कृत्वा वयम् अग्रेपि लघुसिद्धान्तकौमुद्यां नास्ति, संस्कर्ता इत्यत्र सिद्धान्तकौमुद्याम् 800 रूपाणि प्रदर्श्यन्ते. So it's basically a theoretical exercise. So in the word samskarta, you can get 108 forms by doing dvitva at various possible cases. Okay, so that is purely an intellectual exercise. As a general rule, we don't show anachicha. यद् साधुरूपम् इति इदानीं प्रदर्श्यते तत्र द्वित्वं प्रायेण न परिगण्यते, except where we are specifically studying a द्वित्व सूत्र, यथा अचोरहाभ्यां द्वे अनचिच तेषामेव अध्ययनं यत्र ग्रन्थे अस्ति, तद्विहाय सर्वत्र द्वित्वं प्रदर्शनीयम् इति नास्ति. अत्र भवति, तत्र टकारस्य द्वित्वं भवति, नकारस्य द्वित्वं भवति, करणीयम् इति नास्ति. ओके, अग्रे गच्छामः. अग्रिमं सूत्रमस्ति नश्च इति. इदमपि सदृशमेव. It is very similar to the previous sutra. पूर्वं डकारः आसीत्, अत्र तु नकारः अस्ति. तावानेव भेदः, अन्यः कोऽपि भेदः नास्ति. अतः नान्तात् परस्य, नकारान्तात् पदात् परस्य सकारस्य धुडागमः विकल्पेन भवति इति अर्थः. अत्रापि टित् आगमः सकारस्य आदौ भवति. पूर्वं डकारान्तं पदमासीत्, अत्र पदान्ते नकारः अस्ति चेत् तत्रापि धुट् इति आगमः भवति. सन् सः इत्यस्ति, तत्र नकारः सकारः, सकारस्य धुडागमे सन् ध सः इति भवति. पुनः अत्र खरिच इत्यनेन धकारस्य चर्त्वं भवति चेत् सन्त् सः, सन्त् सः इति एकं रूपं, सन् सः इति अपरं रूपम्. एते आगमाः विशिष्य लौकिकसंस्कृते आधिक्येन न श्रूयन्ते, किन्तु वैदिकम् उच्चारणं शृण्वन्ति चेत् तत्र बहुत्र एतादृशाः आगमाः, एवं चयोद्वितीयाः इत्यत्र महाप्राणोच्चारणम् इत्यादि सर्वं वैदिक उच्चारणेषु सम्यक् श्रोतुं शक्यते.
ये वेदाध्यायिनः ते जानीयुः अथवा सावधानं शृण्वन्ति चेत् लौकिकप्रयोगे सर्वे आगमाः एते सर्वेपि विकल्पेन भवन्ति इत्यतः आधिक्येन न श्रूयते। सन् सः एवमेव विद्वान् सः इत्यस्ति चेदपि विद्वान् सः इति तकारस्य श्रवणं भवितुम् अर्हति। धुट् आगमः तस्य चर्त्वेन तकारः। अद्यतन अभ्यासः तत्र रत्नमुड् सेवकः एवं कानिचन पदानि सन्ति तत्र प्रक्रियां प्रदर्श्य साधुरूपाणि पुनः अत्रापि सर्वाणि साधुरूपाणि इत्युक्ते द्वित्वं नाभिप्रेतं द्वित्वं विहाय अन्यत् सन्धिं कृत्वा यानि रूपाणि भवन्ति तानि प्रदर्शनीयानि। अत्र एकः प्रश्नः उत्तमः प्रश्नः वस्तुतः मया एव वक्तुम् इदानीं चिन्तितम्। अन्यः एकः सूक्ष्मः अंशः अत्र अस्ति केनचित् पृष्टं। तत्र धुट् इति आगमः दीयते अग्रे सर्वदा सकारः अस्ति सकारस्यैव धुडागमः इत्यतः धकारः आगमः तस्य खरिच इति चर्त्वेन तकारः क्रियते साक्षात् तकारः एव आगमः दातुं शक्यते किल इति प्रश्नः। Panini is giving a dhakara as the agama. Since the following letter is always sakara, we are adding the dhakara to the sakara. So the next letter is obviously sakara. If it is sakara, always kharicha will apply to convert it into a takara. So why not directly give a takara as the agama? We have the agama takara. Tugagama we have. Similarly, he could have said tud. Kimartam dhakarah kriyate iti prashnaha. तत्रापि विशेषः अस्ति दट् वार्तिक चयोद्वितीयाश्चरि पौष्करसादेरिति वाच्यम्. If you look at that in the Sutra Patha. Okay, so again we are in the Asiddha Kanda. Should always remember that. So Vartika Patha Sahitaha Sutra Patha atra asti. So चयोद्वितीयाः इति वार्तिकम् अत्र अस्ति. चयोद्वितीयाश्चरि पौष्करसादेर् इति वाच्यम्. So 8.4.48 तस्मिन् सूत्रे so नादिन्याक्रोशे पुत्रस्य इत्यस्मिन् सूत्रे इदं वार्तिकं पठ्यते चयोद्वितीयाः शरि इति. वार्तिकानां संख्या तु सूत्रसंख्या इत्येव परिगण्यते. We always treat the number of a vartika as the same as that of the sutra for comparison. So this vartika is 8.4.48 and kharicha is 8.4.55, which means chartva is asiddha to the vartika. Therefore, in this particular case, we cannot apply chayodvitiyaha shari. प्राङ्ख् षष्ठः इति साक्षात् तत्र प्रथमवर्णः आगमः दत्तः तत्र ककारस्य खकारः टकारस्य ठकारः कृतः किन्तु अत्र प्रथमवर्णः आगमः नास्ति. The agama is the fourth letter which is converted to a first letter by kharicha and kharicha is asiddha. So takarah चयोद्वितीयाः इति वार्तिकदृष्ट्या असिद्धः अतः अत्र महाप्राणोच्चारणं न भवति. Converting the dhakara to takara, make sure that there is no mahaprana here. We cannot apply chayodvitiyaha shari here because the chartva is asiddha. So that is the reason he didn't give directly the takara as an agama. He gave it as a dhakara which will get converted to the takara. Okay. Okay, I'll just take one last question. So could he have combined these two to the same sutra, like he combined ngakara and nakara in Gnoh Kuktukshari, dakara and nakara. So dahasi dhut and nascha gives a similar karya for dakara and nakara. So could he have combined these two is a question. It is possible, but the thing is agrimam sutram yadasti.
षि तुक् इति तत्र नकारस्य एव अनुवृत्तिः भवति, डकारस्य अनुवृत्तिः न भवति. So in the next sutra he needs to take ahead only the nakara and not the dakara. Tadartham tatraiva prithak prithak dattva agrima sutre naha ityasya anuvrittihi kriyate. Atra samapayamaha. We will stop here. Just one announcement. There is no exercise discussion session on Sunday. Okay. So भानुवासरे अभ्यासवर्गः न भवति यतः तत्र अन्यः कश्चित् वर्गः अस्ति व्योम्नः. अपि च सोमवासरे on Monday instead of the regular class there will be the exercise discussion. अस्य वर्गस्य पूर्वतनवर्गस्य अभ्यासचर्चा सोमवासरे भविष्यति. So सोमवासरे मया पाठः स्वीकर्तुं न शक्यते, अतः तद्दिने शारदा भगिनी अभ्यासस्य चर्चां करिष्यति. अग्रिमशुक्रवासरे पाठः अनुवर्तते. So no class on Sunday. Monday will be the exercise discussion of this class and the previous class. Next Friday will be the next lesson. Okay. So I also know that the slides I wasn't able to upload because there have been multiple problems with my laptop, etc. So we will upload these slides today itself. Along with today's class, the slides of last Monday and Friday will be uploaded. And before the next class, definitely I will send the complete slide deck. येनाक्षर समाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः. वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं. नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्. धन्यवादाः.